चञ्चलायै नमः पादौ पूजयामि ॐ चपलायै नमः गुल्फो पूजयामि ॐ कान्त्यै नमः जिह्वे पूजयामि ॐ कमलवासिन्यै नमः ऊरू पूजयामि ॐ ललितायै नमः नाभिं पूजयामि ॐ क्षमायै नमः उदरं पूजयामि ॐ गौर्यै नमः हृदयं पूजयामि ॐ कंभकण्ठै नमः कण्ठं पूजयामि ॐ सुवासिन्यै नमः मुखं पूजयामि ॐ स्वर्णकुण्डलायै नमः कर्णद्वयं पूजयामि ॐ कुमार्यै नमः शिरः पूजयामि ॐ योगनिद्रायै नमः पादुकौ पूजयामि श्रीवाराहीदेव्यै नमः अदङ्गपूजां समाप्तयामि ॐ पञ्चम्यै नमः ॐ श्रीदण्डनाथायै नमः ॐ सङ्केतायै नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केतायै नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ श्रीशिवायै नमः ॐ श्रीवार्तालयै नमः ॐ श्रीमहासेनाध्यै नमः ॐ श्री आज्ञाचक्रेश्वर्यै नमः ॐ श्री अर्घ्यै नमः ॐ श्रीवाराहीदेव्यै नमः ॐ श्रीवाराहीदेव्यै नमः ॐ वाराह्यै नमः ॐ वामन्यै नमः ॐ वामायै नमः ॐ भगलायै नमः ॐ वासव्यै नमः ॐ वसुवे नमः ॐ वैदेह्यै नमः ॐ वीरसुवे नमः ॐ बालायै नमः ॐ वरदायै नमः ॐ विष्णुवल्लभायै नमः ॐ वन्दितायै नमः ॐ वसुधायै नमः ॐ वस्यायै नमः ॐ व्यत्यास्यायै नमः ॐ वङ्घिन्यै नमः ॐ बलायै नमः ॐ वसुन्धरायै नमः ॐ वीतिहोत्रायै नमः ॐ वीतरागायै नमः ॐ विहायस्यै नमः ॐ गर्वायै नमः ॐ गर्वायै नमः ॐ घनप्रियायै नमः ॐ काम्यायै नमः ॐ कमलायै नमः ॐ काङ्गिन्यै नमः ॐ रमा ॐ आग्नेयै नमः ॐ याम्यायै नमः ॐ वायव्यै नमः ॐ औत्तरायै नमः ॐ वारुण्यै नमः ॐ ऐशान्यै नमः ॐ ऊर्ध्वायै नमः ॐ अधस्थितायै नमः ॐ पृष्ठायै नमः ॐ दक्षायै नमः ॐ अग्रगायै नमः ॐ वामगायै नमः ॐ हृत्कायै नमः ॐ नाभिगायै नमः ॐ बृहदन्धकरायै नमः ॐ अर्ककायै नमः ॐ स्वर्गगायै नमः ॐ पातालगायै नमः ॐ भूमिगायै नमः ॐ ऐ नमः ॐ श्रियै नमः ॐ वाराह्यै देव्यै नमः ॐ श्रीवाराहीदेव्यै नमः हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममामः तामावाह जातवेदो लक्ष्मीमनपगामिनीं
यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानहम् अश्वपूर्वां रथमत्यां हस्तिनाथा प्रबोधिनीं श्रीणे पद्मोरु पद्माक्षी पद्मसम्भवे पद्मां त्वामहं भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायी च गोदायी धनधायी महाधने धनमेजुषतां देवीं सर्वकामां च देहि मे पुत्रपौत्रं धनं धान्यम् अश्वस्वादिप्रजरथं प्रजनां भवसि माता आयुष्मन्तं करोतु मां धनमग्निर्धनं वायुर्धनं सूर्योधनवसुः धनमिन्द्रो बृहस्पत्वरणं धनमश्नुते चन्द्राभां लक्ष्मीसानां सूर्याभां श्रीमीश्वरीं चन्द्रसूर्याग्निभां श्रीलक्ष्मीमुपास्महे वैनतेया सोमं विपतवतः सोमं धनस्य सोमिनो तु स्वामिनिः न क्रोधो न समासर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपे सदा लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभब्रह्मेन्द्रगङ्गाधरां वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मी मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वलक्ष्मी प्रसन्न मम सर्वदा वराङ्कुशौपासमभीतिमुद्रां करैर्वहन्ति कमलासनस्यां बालार्ककोटिप्रतिभां त्रिनेत्रं भजेऽहमज्ञां जगदीश्वरी त्वाम् ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तुते नारायणी नमोऽस्तुते श्रीवत्समायुष्यमायुर्भैरारोग्यमां पवमानं महीयते धनं धान्यं पशुबहुपुत्रलाभं शतसंवत्सरदीर्घमायुः ऋणरोगादि दारिद्र्यपापक्षुद्रमृच्छवः भयशोकमनस्तापा नश्यन्तु मम सर्वदा श्रिये जाते श्रियानिर्याय श्रियमयोजरतृभ्यो ददातु श्रियवसना अमृतत्वमयान् भजन्ति सत्यः सविता विदध्यान् श्रियं ये वैना त्रच्छयामधादति तं सौषट्कृतं सन्धत्तं सन्धीयते प्रजया पशुबहिस्ति एवं वेद ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ शान्ति शान्ति शान्तिः अस्य श्रीकमलात्मिका कट्कमालस्तोत्रमहामन्त्रस्य भृगुदक्षिणा ऋषयः नानाविधचन्दांसि श्रीकमलात्मिका देवता श्रीबीजं ऐं शक्तिः ह्रीं कीलकम् अखण्डैश्वर्यम् आयुरारोग्यप्रार्थते जपे विनियोगः ज्ञानम् ॐ श्रीकमलात्मिकायै नमः ॐ वासुदेवमयी संघर्षणमयी अनिरुद्धमयी श्रीधरमयी ऋषिकेशमयी वैकुण्ठमयी विश्वरूपमयी अनंत विश्वरूपमयी प्रथमावरणरूपिणी सर्वमाङ्गल्यप्रदचक्रस्वामिनी अनंत समेता श्री
वसुधामयी पद्मनिधिमयी वसुमतिमयी नाकृते महतामयी सूर्यसुतामयी द्वितीया वर्णरूपिणी स्वर्धनप्रदचक्रस्वामिनी अनंत समेता श्रीलं पृथ्वीमयी हम अग्निमयी हम आकाशमयी मम उदकमयी हम वायुमयी नवावर्णरूपिणी सर्वानन्दमयी चक्रस्वामिनी अनंत समेता श्रीकमलात्मिका निवृत्तमयी प्रतिष्ठामयी विद्यामयी शांतिमयी दशमावर्णरूपिणी सर्वपरहर चक्रस्वामिनी अनंत समेता श्रीकमलात्मिका गायत्री सहिता ब्रह्ममयी सावित्री सहिता विष्णुमयी तटिल्लता समरुचि षट्चक्रोपरि संस्थिता महाशक्ति कुंडलिनी विसुतंतुतनीयसी भावानी भावना गम्या भावारण्य कुटारिका भद्रप्रिया भक्तमूर्ति भक्त सौभाग्यदायिनी भक्तिप्रिया भक्तिगम्या भक्तिवस्या वैयापहा शाम्भवी शारदा राजा सर्वाणि सर्वदायिनी शाङ्करी श्रीकरे साध्वी शरच्चन्द्रनिभाहना सातोदरी शान्तिमती निराधारा निरञ्जना निर्लेपा निर्मला नित्या निराकारा निराकुला निर्गुणा निष्कला शांता निष्कामा निर्पप्लवा नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया नित्यशुद्धा नित्यबुद्धा निरवद्धा निरन्तर्या सत्यज्ञानानन्दरूपा सामरस्यपरायणा कपर्दिनी कलामाला कामसुकामरूपिणी कलानिधि काव्य कलारसज्ञानसेवदेहि पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षिण्या परञ्ज्योति परन्धामा परमाणुः परात्परे पासहस्ता पासहन्त्री परमन्त्रविभेदिनी मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका सत्यव्रता सत्यरूपा सर्वन्तर्यामिनी सती ब्रह्मणि ब्रह्मजननी बहुरूपा भराजिता प्रसवित्री प्रचण्डाग्ना प्रतिष्ठा प्रकटाकृतिः प्राणेश्वरी प्राणधात्री पञ्चाशात्पीठरूपिणी विशृङ्खला वीरमाता यस्वसुः मुकुन्दा मुक्तनिलया मूला विग्रहरूपिणी भावग्ना भवरोगग्नि भवचक्रप्रवर्तिनी छन्दस्सारा शास्त्रसारा मन्त्रसारा तलोदरी उदारकीर्तिरुद्धामा वैभवा वर्णरूपिणी जन्म मृत्यु जरा तप्ता जन विश्रान्तिदायिनी सर्वोपानिषदित्कुष्ठा शान्तातीता कलात्मिका अस्त्रशस्त्राणि सर्वाणि तत्कारित्योनिता एतत्समयर्विधं बिभ्रति मुसलं हलं पात्माहिं श्राणिः कवचं मुक्तिमुक्तिफलप्रदं पठेति सन्ध्यारक्षार्थं घोरचित्रनिवर्तितं वातालिमे शिरः पातु घोराहि फालमुत्तमं नेत्रे वराहवदना पातु कर्णौ तथाञ्जलि भ्रूणं मे रुन्धिनी पातु मुखं मे पातु जन्धिनी पातु मे मोहिनी
ఓం శ్రీ వరాహి దేవ్యై నమః. ఓం కాత్యాయనాయ విద్మహే కన్యాకుమారి ధీమహి తన్నో దుర్గే ప్రచోదయాత్. ఓం మహాదేవ్యై చ విద్మహే విష్ణుపత్న్యై చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్. ఓం శ్రీ వీణాపాణ్యై చ విద్మహే బ్రహ్మపత్న్యై చ ధీమహి తన్నో వాణీ ప్రచోదయాత్. ఓం శ్రీదేవ్యై నమః. వేదోక్త సువర్ణ దివ్య మంత్రపుష్పం సమర్పయామి. ప్రదక్షిణ నమస్కారాన్ని సమర్పయామి. నమస్కారాన్ని సమర్పయామి. మనసా వరసా శిరసా దృష్ట్యా మనసా అవసాదన పద్మాకరభ్యాం కర్ణాభ్యాం ప్రణవోష్టాంగ ఉచ్యతే. ఓం శ్రీదేవ్యై నమః. నమస్కారాన్ని సమర్పయామి. ఓం శ్రీదేవ్యై నమః. ఛత్రం విజయామి, చామరం విజయామి, నృత్యం దర్శయామి, గీతం శ్రావయామి, ఆందోళికారోహయామి, అశ్వానారోహయామి, గజానారోహయామి. సమస్త రాజోపచార భక్తోపచార శక్తోపచార మంత్రోపచార సర్వోపచార పూజాం సమర్పయామి. మంత్రహీనం క్రియాహీనం యత్పూజితం భక్తిహీనం జగదంబికే. ఓం శ్రీ వారాహి దేవి నమః. అనయ ధ్యాన ఆవాహనాది షోడశోపచార పూజాం చ కరిష్యే. సర్వేషాం స్వస్తిర్భవతు, సర్వేషాం శాంతిర్భవతు, సర్వేషాం పూర్ణం భవతు, లోకా సమస్తా సుఖినో భవంతు.